আগে জয় জগন্নাথ। हरी बोलो, हरी हरी बोलो, हरी हरी बोलो, हरी बोलो, हरी हरी बोलो, हरी हरी बोलो। हरी बोलो, हरी हरी बोलो, हरी हरी बोलो। अतः पंचदशोऽध्याय श्रीभगवानुवाच पुरजमूलमरधशाखामश्वतत्प्रारुराव्ययम् छन्दांसि यस्य पर्णानि यस्तवेद स वेदवित् अधोश्चादो प्रसुता तस्य शाखा गुणा प्रवृता विषया प्रमाणा अधस्तमूलान्यनुसन्ततानि कर्मानुबन्धीनि मनुष्यलोके नरुपमशय्य तथोपलभ्यते चादनसर्दिन सम्प्रतिष्ठा अस्य तथमेन सुविरूढमूढम् असङ्गशस्त्रेण दृढेन चित्वा ततपदं गतपरिमार्गितव्यं यस्मिन् गता न निवर्तन्ते वै यः त्वमेव चाद्यं कुरुषा प्रपद्ये यथा प्रकृते प्रसुता पुराणी निर्माणमोहजितसङ्गदोषाद्यत्वं नित्याभिनिवृतकामा द्वन्द्वै विमुक्तै सुखदुःखसङ्गे वायुर्गन्धा निवासयात् श्रोतं चक्षुरसनं च रसनं घ्राणमेव च अधिष्ठाय मनश्चाय विषयानुपसेवते यदाग्नौ तद्दाजो विद्धि माम् हरी बोलो, हरी हरी बोलो, हरी हरी बोलो। पुष्पाणि चौषधी सर्वेषु भूत्वा रसात्मकः अहं वैश्वानरो भूत्वा प्राणिनां देहमाश्रितः प्राणपानं समायुक्ता पचाम्यन्नं चतुर्विधम् सर्वस्य चामृति सन्निविष्टमतस्मृतिज्ञानं समपोहनं च वेदे च सर्वैरहमेव वेद्य वेदान्तकृतवेदविद्धेव चाहम् तमेव पुरुषौ लोके क्षरश्चाक्षर एव च क्षरः सर्वाणि भूतानि कुटस्थः उच्यते उत्तमा पुरुषस्तन्या परमात्मा निदाहृतम् जो लोकत्रयमाविश्यं विभरतं व्ययैश्वर तस्मादक्षरमतोऽपि क्षरदापि चोत्तमः अतस्मिन् लोके च वेदे च प्रथितः पुरुषोत्तमः सर्वं विभाजन्ति मां सर्वभावेन भारत।